शतरुद्रियम्। व्यास उवाच। प्रजापतिनां प्रथमं तेजसां पुरुषं प्रभुं भुवनं भूर्भुवं देवं सर्वलोकेश्वरं प्रभुम् ईशानां वरदं पार्थं दृष्टवानसि शङ्करं तं गच्छ शरणं देवं वरदं भुवनेश्वरं महादेवं महात्मानं मीशानां जटिलं शिवं त्र्यक्षं महाभुजं रुद्रं शिखिनं चीरवासनं महादेवहरं स्थानुं वरदं भुवनेश्वरं जगत्प्राधानमधिकं जगत्प्रीतमधीश्वरं जगद्योनिजगद्वीपं जयनं जगतो गतिं विश्वात्मानं विश्वसृजं विश्वमूर्तिं यशस्विनं विश्वेश्वरं विश्ववरं कर्मणामीश्वरं प्रभुं शम्भु स्वयम्भू भूतेशं भूतभव्यो भवोद्भवं योगं योगेश्वरं सर्वं सर्वलोकेश्वरेश्वरं सर्वश्रेष्ठं जगत्श्रेष्ठं वरिष्ठं परमेष्ठिनं लोकत्रयविधातारमेकं लोकत्रयाश्रयं सुदुर्जयं जगन्नाथं जन्ममृत्युजरातिगं ज्ञानात्मानं ज्ञानगम्यं ज्ञानश्रेष्ठं सुदुर्विदं दातारं चैव भक्तानां प्रसादाविहितान् वरान् तस्य पारिषदा दिव्या रूपे नानाविधैर्विभो वामना जटिला मुण्डा ह्रस्वग्रीवमहोदरा महाकाया महोत्साया महाकर्णस्तदा परे आनने विकृते पादे पार्थवेशैश्च वैकृते ऋद्धशेषमहादेव पूज्यमानो महेश्वरः स शिवस्तात तेजस्वी प्रासाद्यादितेग्रतः तस्मिन् घोरे सदा पार्थ सङ्ग्रामे रोमहर्षिणे द्रोणिकर्णकृपे गुप्तां महेश्वासे प्रहारिभिः कस्तांसेन तदा पार्थ मनसापि प्रदर्श्यते रीते देवान् महेश्वास बहुद्रूपान् महेश्वरात् पथ्यादुमुत्सते कश्चिन् तस्मिन् ग्रतः स्थिते न हि भूतं समं तेन त्रिषु लोकेषु विद्यते गन्धेनापि हि सङ्ग्रामे तस्य क्रुद्धस्य शत्रवः विसंज्ञाहतभूयिष्ठ्वा वेपन्ति च पतन्ति च। तस्मै नमस्तु कुर्वन्तो देवास्तिष्ठन्ति वै दिवि ये चान्ये मानवा लोके ये च स्वर्गजितो नराः ये भक्ता वरदं देवं शिवरुद्रमुमापतिम् इह लोके सुखं प्राप्येत् यान्ति परमागतिं। नमस्कुरुष्व कौन्तेय तस्मै शान्ताय वै सदा रुद्राय सतिकण्ठाय कनिष्ठाय सुवर्चसे कपर्दिने करालाय हर्यक्षवरदाय च याम्याय रक्तकेशाय सद्वृते शङ्कराय च काम्याय हरिनेत्राय स्थानवे पुरुषाय च हरिकेशाय मुण्डाय कनिष्ठाय सुवर्चसे भास्कराय सुतीर्थाय देवदेवाय रंहसे बहुरूपाय सर्वाय प्रियाय प्रियवाससे उष्णीष्णे सुवक्त्राय सहस्राक्षाय मीडुषे गिरीशाय सुशान्ताय पतये चीरवाससे हिरण्यवाहवे राजन्नुग्राय पतये दिशां पर्जन्यपतये चैव भूतानां पतये नमः वृक्षाणां पतये चैव गवां च पतये तथा वृक्षैरावृत्तकायाय सेनान्ये मध्यमाय च श्रुवहस्ताय देवाय धन्विने भार्गवाय च बहुरूपाय विश्वस्य पतये मुञ्जवाससे सहस्रशिरसे चैव सहस्रनयनाय च सहस्रबाहवे चैव सहस्रचरणाय च शरणं गच्छ कौन्तेय वरदं भुवनेश्वरम् उमापतिं विरूपाक्षं दक्षं यज्ञनिवर्हनं प्रजानां पतिमव्यग्रं भूतानां पतिमव्ययं कपर्दिनं वृषावर्तं वृषनाभं वृषध्वजं वृषदर्पं वृषपतिं वृषशृङ्गं वृषर्षभं वृषाङ्कं वृषभोदारं वृषभं वृषभेक्षणं वृषायुधं वृषशरं वृषभूतं महेश्वरं महोदरं महाकायं दीपचर्मनिवासिनं लोकेशं वरदं मुण्डं ब्राह्मण्यं ब्राह्मणप्रियं त्रिशूलपाणिं वरदं खड्गचर्मधरं शुभं। पिनाकिनं खड्गधरं लोकानां पतिमीश्वरं प्रपद्ये शरणं देवं शरण्ये चीरवासनं। नमस्तस्मै सुरेशाय यस्य वैश्रवणसखा सुवाससे नमो नित्यं सुव्रताय सुधन्विने। धनुर्धराय देवाय प्रियधन्वाय धन्विने धन्वन्तराय धनुषे धन्वार्चाय ते नमः। उग्रायुधाय देवाय नमः सुरवराय च नमस्तु बहुरूपाय नमस्ते बहुधन्विने। नमस्तु स्थाणवे नित्य नमस्तस्मै सुधन्विने नमस्तु त्रिपुरघ्नाय भवघ्नाय च वै नमः। वनस्पतीनां पतये नराणां पतये नमः। मातॄणां पतये चैव गणानां पतये नमः। गवां च पतये नित्यं यज्ञानां पतये नमः। अपां च पतये नित्यं देवानां पतये नमः। पुष्णोदन्तविनाशाय त्रक्षाय वरदाय च हराय नीलकण्ठाय स्वर्णकेशाय वै नमः। ॐ शान्तिः। ॐ शान्तिः। ॐ शान्तिः।